मनोरूपेषु कोदण्डा पञ्चतन्मात्रसायका। निजारुणप्रभापूरमच्चद्ब्रह्माण्डमण्डला। चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा। कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता। अष्टमी चन्द्रबिभ्राजदलिकस्थलशोभिता। मुखचन्द्रकलङ्काभमृगनाभिविशेषिका। वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका। वक्त्रलक्ष्मीपरीवाहचलन्मीनाभलोचना। नवचम्पकपुष्पाभनासादण्डविराजिता। ताराकान्तितिरस्कारी नासाभरणभासुरा। कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा। ताटङ्कयुगलीभूततपनोडुपमण्डला। पद्मरागशिलादर्शपरिभाविकपोलभूः। नवविद्रुमबिम्बश्रीन्यक्कारीरदनच्छदा। शुद्धविद्याङ्कुराङ्कारद्विजपङ्क्तिद्वयोज्ज्वला। कर्पूरवीटिकामोदसमाकर्षिदिगन्तरा। निजसल्लापमाधुर्यविनिर्भर्त्सितकच्छपी। मन्दस्मितप्रभापूरमच्चत्कामेशमानसा। अनाकलितसादृश्यचिबुकश्रीविराजिता। कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा। कनकाङ्गदकेयूरकमनीयभुजान्विता। रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता। कामेश्वरप्रेमरत्नमणिप्रतिपनस्तनी। नाभ्यालवालरोमालिलताफलकुचद्वयी। लक्ष्यरोमलताधाराता समुन्नेयमध्यमा। स्तनभारदलन्मध्यपट्टबन्धबलित्रया। अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी। रत्नकिङ्किणिकारम्यरशनादामभूषिता। कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता। माणिक्यमुकुटाकारजानुद्वयविराजिता।